ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थ स्कंध द्वितीयोऽध्यायः। भगवान शिव और दक्ष प्रजापति मध्य मनोमालिन्य। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। विदुरोवाच भवे शीलवतां श्रेष्ठे दक्षो दुहितृवत्सल विद्वेषम् अकरोत् कस्मात् अनादृत्यात्मजां सतीं। कस्तं चराचरगुरुं निर्भैरं शान्तविग्रहम् आत्मारामं कथं द्वेष्टि जगतो दैवतं वा। एतदाख्याहि मे ब्रह्मन् जामातु श्वशुरस्य च विद्वेषस्तु जतः प्राणान् तत्यधि दुस्त्यजान् सती। मैत्रेयो उवाच पुरा विश्वसृजां सत्रे समेताः परमर्षयः तथा मरगणा सर्वे सानुगा मुनयोऽग्नयः। तत्र प्रविष्टं ऋषयो दृष्टार्थं विवरोचिषा भ्राजमानं वितिमिरं कुर्वन्तं तन्महत्सदः। उदतिष्ठन् सदस्यास्ते स्वधिष्णोऽप्य सहाग्नयः ऋते विरन्तिं सर्वं च तद्भासात् क्षिप्तचेतसः। सदसस्पतिर्भिदक्यो भगवान् साधु सत्कृतः अजं लोकगुरुं नत्वा निशसाद तदाज्ञया। प्राङ्निसर्नं रूढं दृष्ट्वा नामृच्छत् तदनादृतः उवाच वामं चक्षुभ्याम् अभिवीक्ष्य दहन्निव। श्रूयतां ब्रह्मर्षयो मे सह देवासाग्नय साधूनां ब्रुवतो वृत्तं नाज्ञान् अन्न चमत्सरात्। मयं तु लोकपालानां जसोघ्नो निरपत्रपः सद्भिराचरितः पन्था येन स्तब्धेन दूषितः।
एष मे शिष्यतां प्राप्तो जन्मे हि दुहितुर्ग्रहीत् पाणिं विप्राग्निमुखत सावित्र्या इव साधुवत् गृहीत्वा मृगसा वाक्या पाणिं मर्कटलोचन प्रत्युत्थानाभिवादार्हे वाचाप्यकृतनोचितम् लुप्तक्रियाया शुचये मानिने भिन्नसे तवे अनिच्छन्नप्यदाम्बाळां शूद्रायेवोषित सतीं गिरम् प्रेतावासेषु घोरेषु प्रेतैर्भूतगणैर्वृतः उन्मत्तपन्नग्नो व्यक्तकेशो हसन् रुदान् चिताभस्मकृतस्नान प्रेतशृङ्नस्तिभूषणः शिवोपदेश्य शिवो मत्तो मत्तजनप्रिय पतिः प्रमथभूतानां तमोमात्रात्मकात्मनाम् तस्मादुन्मादनाथाय नष्टशौचाय दुर्हृदे दत्तावत् मया साध्वी चोदिते परमस्त्रिणा मैत्रेय उवाच विनिन्दैवं स गिरिशम् अप्रतीपम् अवस्थितं दक्षोत्थाप उपस्पृश्य रुद्धः शत्रुं प्रचक्रमे अयं तु देवजन इन्द्रोपीन्द्रादिभिर्भवः सहभागं न लभतां देवैर्देवगणाधमा निषिध्यमानः सदस्यमुख्यै दक्षो गिरित्राय विसृज्य शापं तस्माद्विनिष्क्रम्य बिवृद्धमन्युर्जगाम कौरव्यनिजं निकेतनम् विज्ञाय शापं गिरिशानुगाग्रणीर्नन्दीश्वरो रोषकसाय दूषितः दक्षाय शापं विससर्ज दारुणं जे चन्नमोदं सदवाच्यतां द्विजा जो एतन्मृत्युमुद्दिश्य भगवत्य प्रतिद्रुहि दृहत्यज्ञः पृथग्दृष्टि तत्त्वतो विमुखो भवेत् गृहेषु कुटधर्मेषु सक्तो ग्राम्य सुखेच्छया कर्मतन्त्रं वितनुते वेदवाद विपन्नधी बुद्ध्या पराभिध्यायिन्या विश्रुतात्मगतिः पशु स्त्रीकामोऽसोऽस्त्वतीतरां दक्षो वस्तमुखोचिरात् विद्या बुद्धिरविद्यायां कर्ममयामसौ जडः संसरन्तु ह्यजेचां मुमनु सर्वावमानिनम् गिरः श्रुताया पुष्पिन्या मधुगन्धेन भूरिणा मत्नातुन्मिथतात्मानः सम्मुह्यन्तु हरद्विषः सर्वभक्षा द्विजावृत्तैर्धृतविद्या तपोव्रता वित्तदेहेन्द्रियारामा जातका विचरन्तु यः तस्यैवं ददतः शापं श्रुत्वा द्विजकुलाय वै भृगु प्रत्यसृजच्छापं ब्रह्मदण्डं दुरत्ययम् भवव्रतधरा जे च तान् समनुव्रता पाखण्डिनस्ते भवन्तु सत्शास्त्रपरिपन्थिनः नष्टशौचा मूढधियो जटाभस्मास्त्रिधारिणः विशन्तु शिवदीक्षायां यत्र दैवं सुरासवम् ब्रह्म च ब्राह्मणांश्चैव यज्जुह्यं परिनिन्दतः सेतुं विधारणं पुंसा मतः पाखण्डमाश्रितः एष एव हि लोकानां शिवः पन्था सनातनः जं पूर्वे चानुसन्तस्तुर्यत्प्रमाणं जनार्दन तद्ब्रह्म परमं शुद्धं सतां वर्त्म सनातनं विगर्ह्य जातपाषण्डं दैवं वो यत्र भूतराट् मैत्रेयोवाच तस्यैवं वदतः शापं भ्रुवुः स भगवान् भव निश्चक्रामो ततः किञ्चित् विमना इव सानुगः तेऽपि विश्वसृजः सत्रं सहस्रपरिवत्सरान् संविधाय महेश्वास जत्रेज्य ऋषो हरिः
आप्लुत्या बभृतं यत्र गंगा जमुनान्विता विरोधेनात्मना सर्वे स्वं स्वं धाम जजुस्ततः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षशापो नाम द्वितीयोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।